श्रीमहागणाधिपतये नमः। हरिः ॐ। आतोना इन्द्रक्षुमन्तं चित्रं ग्राभं संगृभाय महाहस्ती दक्षिणेन विद्महित्वा तुविकूर्मिं तुविदेष्णं तुविमाघं तुविमात्रमवोभिः न हित्वा शूरदेवानमर्ता सोदित्सन्तं भीमन्नगां वारयन्ते एतोऽन्विन्द्रं सवामेषानम्बस्य स्वराजं न राधा सामर्दिशन्नः प्रस्तोषदुपागाशिषत्सवत्सामागीयमानम् अभिराधा सा जुगुरतो आनो भरदक्षिणेनाभिसव्येन प्रमृषा इन्द्रमानो वसोर्निर्भाको उपक्रमः सा भारधुषता धृष्णो जनानाम् अदाशुष्करस्य वेदाः इन्द्रयौनुते अस्ति वाजो विप्रेभिः सनित्वः अस्माभिः सुतं सानुहे सद्यो जुवस्ते वाजा अस्मभ्यं विश्वश्चन्द्राः वसैश्चमक्षुजारन्ते गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रावस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः नः शृण्वन्नोतिभिः सीदसादानम् इषुसीद गणपते गणेशत्वामाहुर्विप्रातमं कवीनां न ऋते तत्क्रियते किञ्चनारे महामर्कं माघवं चित्रमच्च अभिख्यानो मघवन्नादामानां सखे बोधिवासुपते सखीनां रणं कृधिनकृत्सत्यचुष्मा भक्ते चिदाभाजा रागे अस्मान् ॐ शान्तिः शान्तिः शान्तिः।